इत्युक्ते व्यसने व्यसनम इत्युक्ते धूम्रपानम मदिरापान इत्यादि सर्वम अनैतिक कार्याणि। तो मित्रस्य परीक्षा तदा भवति यदा वयं दुर्मार्गं प्रति गच्छामः। तस्मिन् समये यदि अस्माकं मित्रम् अस्माकं न अवरोधयति तर्हि तदस्माकं मित्रं नास्ति। तर्हि मित्रस्य परीक्षा व्यसनसमये भवति। शूरस्य परीक्षा यः शूरवीरः भवति, सैनिकाः, तेषां परीक्षा रणाङ्गणे भवति। विनये भृत्य परीक्षा, भार्यायाः परीक्षा विनयपूर्वकं भवति। सा कथं गृहस्य कार्याणि सम्पादयति, गृहजनानां सह कथं व्यवहारम् आचरति। दानपरीक्षा दुर्भिक्षे, यदा अस्माकं समीपे किमपि खादितुं न भवति, किमपि दातुं न भवति, तस्मिन् समये यदि कोऽपि आगच्छति, तस्मिन् समये वयं तस्य कृते किं दद्मः, तेषां पोषणं कथं कुर्मः, तस्मिन् समये अस्माकं परीक्षा भवति। अस्तु, अधिकं कालं न व्यापयामः। अधुना सः समयः समागतः अस्ति यस्य कालस्य प्रतीक्षायां वयं सर्वेरपि आस्मः। ध्येयं सदा परिभवग्नमभीष्टदोहम् तीर्थास्पदं शिवविरिञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपूतम् वन्दे महापुरुषते चरणारविन्दम्। जानतिमिरान्धस्य ज्ञानानन्दं शलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सर्वेऽपि नमो नमः। यथा अत्र महोदयः माम् आहूतवान्, अहं तु तथा कश्चित् नास्ति, किन्तु मम सौभाग्यमस्ति सर्वप्रथमम् उत्तरप्रदेशसंस्कृतसंस्थानं प्रति अहं धन्यवादं करोमि। यतोहि 2018 यदा अहं जानामि, आरम्भिकः कालः यदा आसीत् संस्थानस्य, तदारभ्य अहमपि अनया संस्थया युक्तः अभवम्। अनन्तरम् आन्लैन् माध्यमेन, पूर्वं तु आफ्लैन् एव आसीत्, अनन्तरं पुनश्च आन्लैन् माध्यमेन अपि कोरोना काले इयं योजना आरब्धा। तु ये अस्य संस्थानस्य निदेशकाः वर्तन्ते, विनय श्रीवास्तव महाभागाः, अहं महोदयेभ्यः धन्यवादं वितनोमि। यतोहि तेषाम् अनुकम्पया, यतोहि भाषा शासनस्य अधीना इयं संस्था अस्ति, तर्हि तेन अनुमतिः दत्ता अत्र एवं विधं कार्यं कर्तुं। न केवलं किञ्चित् कालं यावत्, अपि तु कोरोना कालतः आन्लैन् शिक्षणयोजना इदानीं यावत् चलति, अग्रेपि मन्ये चलिष्यति। तर्हि अध्यक्षमहोदयानां प्रति अहं धन्यवादं वितनोमि। तथा च ये अस्य कार्यक्रमस्य परिकल्पकाः सन्ति, येषां पार्श्वे एतत् सर्वं विवरणं भवति, किं कार्यं करणीयं किं न करणीयं, तादृशाः भगवान् सिंह महोदयाः, दिनेश मिश्र महाभागाः,
तथैव च संस्थानस्य अन्ये अधिकारिणः। इतोपि संस्थानस्य यत् प्रशिक्षणं भवति तस्य प्रशिक्षणप्रमुखाः श्रीमन्तः सुधीष्टमिश्रमहाभागाः वर्तन्ते। अहं महोदयान् अपि प्रणमामि। तथैव यत् प्रशिक्षणं चलति, पाठ्यक्रम निर्माण योजना चलति, तस्य समन्वयगणः अस्ति। तत्र त्रयः जनाः तस्मिन् वर्तन्ते। श्रीमन्तः धीरज मैथाणी वर्याः, श्रीमन्तः दिव्यरंजन महोदयाः, सुश्री राधा महोदयाः च। अहम् एतेभ्यः सर्वेभ्यः अपि धन्यवादं वितनोमि, यतोहि सततरूपेण एते आदिनं निरीक्षणं परीक्षणं च कुर्वन्तः व्यस्ताः भवन्ति। अनन्तरं ये अस्य समापनसत्रम् आसीत्, ह्यः एव अनुजाः, प्रियानुजाः महेन्द्रमिश्रमहाभागाः मम पार्श्वे दूरवाणीं कृतवन्तः। महोदय, एकं सत्रं स्वीकरणीयमस्ति सुभाषितस्य, तत्र अस्ति समापनसत्रम्। अहं तु वक्ता तथा नास्मि, पाठनं पठनं च एव कर्तुं इच्छामि, जानामि। किन्तु महोदयस्य इच्छा आसीत्, ततः अहं चिन्तितवान् अस्तु भवतां यदि इच्छा अस्ति भवेत्, समस्या नास्ति। यतोहि अत्र अहं किमपि वक्तुं न आगतवान्, केवलम् अहं भवद्भिः साकं परस्परं संवादं कर्तुम् आगतवान्। तर्हि 5 निमेषम् अथवा 10 निमेषम् अधिकाधिकम् अहं वदिष्यामि। अनन्तरं भवद्भिः साकम् अस्माकं चर्चा भविष्यति, संवादः भविष्यति, कथं सुभाषितानाम् उच्चारणं करणीयम्, अस्य लाभः कः अस्ति। सर्वप्रथमं तु यदि व्याकरणदृष्ट्या पश्यामः चेत् अत्र सुभाषितमस्ति, अस्य शब्दस्य निष्पत्तिः का। अत्र निष्पत्तिः व्युत्पत्तिः भेदद्वयं भवति। निष्पत्तिः इत्युक्ते कथं जनरेट् भवति, तत्र कथं तस्य उत्पत्तिः तस्य भवति, नाम तस्य शब्दस्य। तर्हि सुभाषितम् इति पदमस्ति, तस्मिन् सु इति उपसर्गपूर्वकं तत्र भाषा स्पीच मध्ये इतच् प्रत्ययः भवति। किन्तु केचन विद्वांसः सन्ति, वदन्ति न महोदय, सुभाषितं मध्ये भाषा इतच् प्रत्ययं न कुर्वन्तु, अपि तु भाष धातुं योजयन्तु, तथा च तत्र ता प्रत्ययं योजयन्तु। नपुंसकलिङ्गवाची तत्र भविष्यति, तदा सुभाषितम् इति शब्दः निष्पन्नः भवति। व्युत्पत्तिः का। तर्हि व्युत्पत्तिः नाम तस्य प्रक्रियां वदति, किम् अस्ति शब्दस्य तत्र प्रक्रिया का अस्ति, का अर्थस्य कः। तर्हि सुष्ठु, सु इत्यनेन सुष्ठु शोभनं, भाषितम् इत्युक्ते भाषणं, वचनं। यत् अस्माकं सुष्ठु भाषणं भवति, एक निमेष केवलम् अहं स्वीकरोमि, ऑन करोमि एतत्। तर्हि यत् सुष्ठु भाषणं भवति तद् भवति सुभाषितम्। तर्हि सुष्ठु भाषणं केन कृतं, कश्चित् विशिष्टः व्यक्तिः करोति तदा भवति। यथा ह्यः एव एकेन महोदयेन साकम् अहं वार्तालापं कुर्वन् आसम्। पृष्टवान् महोदयः, सुभाषितं किं भवति। महोदयेन उक्तं यत् बुधैः उच्यन्ते, यत् सुन्दरं भाषणं, सुन्दरं वचनं बुधैः कथ्यन्ते, तद् भवति सुभाषितम्। अहं चिन्तयामि तथा न। यः कोऽपि सुष्ठु वचनं वदति, सुष्ठु मधुरं समीचीनं वचनं वदति, तदेव सुभाषितम्। एतत्तु अभवत् सुभाषितं नाम। तर्हि ग्राह्यं कथं भवति। सुभाषितं भवति सरलं, बहु अत्र क्लिष्टपदानि न भवन्ति, सरलाः शब्दाः तत्र भवन्ति, येन बालाः अपि तत्र अवगन्तुं शक्नुवन्ति। अनन्तरं नाम तत्र आनन्दप्रदायकं कथनं भवति। सुभाषितस्य इतोपि बहवः तत्र अर्थाः सन्ति न। एकं तु सुष्ठु कथनम्, उचितं कथनं यदस्ति
तस्मिन्नपि अस्माकं सुभाषिते एव सुभाषितं वक्तुम् एकं सुभाषितं यथा तत्र अस्ति अहं तत् वदामि न नलञ्च हृत सर्वस्वमुपलभ्येदमब्रवीत् बृहत्सेनामतिशयां तां धात्रीं परिचारिकां हितं सर्वार्थकुशलामनुरक्तां सुभाषिताम्। नाम यः हितं करोति सर्वार्थ सर्वस्मिन् कुशलतां प्रतिपादयति जनाः तेन कुशलाः भवन्ति। महोदयस्य उदाहरणं कथं भवतां प्रश्नः भवितुं शक्नोति। कथं वदति महोदय अनेन कुशलाः भवन्ति। तर्हि अस्य एव कथनस्य आशयस्य उत्तरम् अस्ति हितोपदेशः पंचतन्त्रम्। पंचतन्त्रस्य कथा प्रसिद्धा एव। तत्र का कथा अस्ति यत् एकस्य राज्ञः चत्वारः पुत्राः आसन्, चत्वारोऽपि मूर्खाः आसन्। तर्हि एकः अपि यदि पंडितः भवति, विद्वान् भवति, तदा तस्य राज्यस्य पालनं कर्तुं शक्नोति स्म, शासनं कर्तुं शक्नोति स्म। किन्तु सर्वेपि मूर्खाः। तदा सः घोषणां कृतवान् यः एतान् सर्वान् अपि शिक्षयिष्यति चतुरः छात्रान् अहं तेभ्यः अथवा तस्मै अर्धराज्यं दास्यामि। अनन्तरं विष्णु शर्मा महोदय आगतवान्, शिक्षितवान्। तु इयं नाम परम्परा अग्रे अस्ति, तेन माध्यमेन ज्ञानं भवति यत् एते सुभाषितस्य गुणाः सन्ति। यतोहि अधिकं भाषणं न करणीयं, शीघ्रं शीघ्रम् अहं चलामि। सुभाषितस्य ग्रन्थाः के? एकं तु अत्र विभागत्रयं वयं कुर्मः सरलरूपेण। प्रथमः विभागः तु कथासाहित्यस्य। कथा नाम तस्मिन् कथारूपेण लघु लघु कथाः भवन्ति, तस्मिन् मध्ये मध्ये एकम् एकं सुभाषितम् आगच्छति। यथा हितोपदेशः, पंचतन्त्रं, न इतोपि जातककथाः। तस्मिन् किमस्ति, कथा भवति, मध्ये आरम्भे अन्ते च न एकः श्लोकः भवति। सः श्लोकः सुष्ठु वचनसहितं भवति, तस्मिन् मधुरं वचनं भवति, किमपि बोधयति, शिक्षां ददाति, तदा तद् भवति सः प्रथमः वेदः कथासाहित्यस्य। इतोपि नीतिग्रन्थेषु अपि सुभाषितानां तत्र उल्लेखः प्राप्यते। नीतिग्रन्थाः के? यथा इदानीम् अहं किञ्चित् कालानन्तरं दर्शयिष्यामि, भवन्तः अपि उच्चारणं करिष्यन्ति। भर्तृहरेः नीतिशतकम्। नीतिशतके तत्र 100 श्लोकाः तत्र सन्ति। तस्मिन् विविधानां पद्धतीनां तत्र उपयोगः अस्ति। धैर्यपद्धतिः, विद्वत्पद्धतिः, मूर्खपद्धतिः इत्यादयः। तेन जनानां शिक्षणबोधनं च तत्र अस्ति। तथैव चाणक्यनीतिः, विदुरनीतिः, वेतालभट्टस्य नीतिप्रदीपः इति ग्रन्थः, घटकर्परस्य नीतिसारः इति ग्रन्थः अस्ति। तथैव वररुचेः नीतिरत्नम् इति ग्रन्थः अस्ति। नाम एते नीतिग्रन्थाः सन्ति। तत्र नीतिरूपेण सुभाषितानां तत्र वर्णनं कृतमस्ति। अनन्तरं यत् अस्माकं लौकिकसाहित्ये प्राप्यते, साहित्येषु, सामान्येषु साहित्येषु, यथा महाभारते, रामायणे न इत्यादिकम् अधुना आधुनिके काव्येपि पठामः चेत् तत्र महाकविकालिदासस्य काव्येषु पश्यामः, भारवेः काव्येषु पश्यामः न तत्र ते सुभाषितानां नाम तत्र भेदद्वयं भवति। एकः तु भवति यत् पूर्णः श्लोकः भवति, सः भवति तत्र सुभाषितं भवति। किन्तु यत्र एकस्मिन्नेव चरणे भवति तत्र भवति सूक्तिः, सुन्दरा उक्तिः इति सूक्तिः। नाम एकस्यामेव पंक्तौ भवति अथवा एकस्मिन्नेव चरणे भवति न। यथा कमपि एकं श्लोकं स्वीकुर्मः, परोपकारार्थमिदं शरीरं। तु एकमेव इदं शरीरं परोपकारार्थम् अस्ति। अथवा विद्या धनं सर्वधनप्रधानं सूक्तिः अस्ति, सुभाषिते अपि अस्ति, किन्तु अन्तिमे यद् भवति सूक्तिरूपेण अपि अस्ति। तर्हि एवं प्रकारेण मुख्यविषयाः पश्यामः चेत्
ज्ञानं विद्या मित्रता सदाचरणं समयः कर्म न इत्युक्ते समयपालनं कथं कर्तव्यं कर्म कीदृशं कर्म करणीयं कीदृशं न करणीयं नाम सर्वे तु तत्र वेदान्तशास्त्रम् इत्यादिकं न पठिष्यन्ति खलु अतः तेषां कृते सरलं साहित्यम् आवश्यकं शिक्षा धर्मः कीदृशः न तत्र धर्मस्य 10 गुणाः तत्र उल्लिखिताः सन्ति संयमः विवेकः इत्यादिकं तु एवं प्रकारेण सुभाषितानां वयं गुणं पश्यामः चेत् जीवने सदाचारस्य स्थापना सत्संगतिः कथय किं न करोति पुंसां पुरुषाणाम् इत्युक्ते केवलं मनुष्याणां तत्र पुरुषाणाम् एव नास्ति यत् महिलानां सत्संगतिः न करोति न तत्र पुरुषाणां नाम मनुष्याणां संगतिः कथय किं न करोति कहो क्या नहीं करती इत्युक्ते सर्वमपि करोति नैतिकता तत्र बोधयति चरित्र निर्माणं कथं करणीयम् अत्रैव अस्ति न वित्तं यत्नेन रक्षेत वृत्तं क्षम्यतां वृत्तं यत्नेन संरक्षेत वित्तमायाति याति च न तर्हि सुभाषितमेव तु अस्ति यतोहि धनं तु आगच्छति गच्छति किन्तु महोदय किञ्चित् कालानन्तरं करोतु थोड़ी देर बाद इधर तु धनम् आगच्छति गच्छति किन्तु यद् अस्माकं चरित्रम् अस्ति तत् शीलम् अस्ति तत् सर्वदा भवति अत्र इतोपि प्रेरणायाः स्रोतांसि तत्र भवन्ति न इतोपि ज्ञानस्य पोषणं भवति केवलम् अहं शीघ्रं वदामि यतोहि किञ्चित् अग्रेपि चलनीयमस्ति न केवलम् एतदेव भवति ये इच्छन्ति यत् महोदय अहं संस्कृतभाषां पठितुम् इच्छामि शिक्षितुम् इच्छामि तर्हि सुभाषितस्य का उपयोगिता तदा सुभाषितेषु किं भवति विभक्ति ज्ञानं भवति छन्दसः ज्ञानं भवति न उच्चारणं कथं करणीयं कीदृशं करणीयम् एतद् ज्ञानं भवति वाक्याभ्यासाय नाम सौविध्यं तत्र भवति तेन प्रासंगिकता का तु तथैव शिक्षायां सुभाषितानां समावेशः भवति आधुनिके काले यदा पश्यामः चेत् न काव्ये भाषणे प्रेरकलेखने च सदुपयोगः भवति यदा वयं सुभाषितानां सूक्तीनां प्रयोगं कृत्वा कमपि वाक्यं वदामः इतोपि तस्मिन् लालित्यं भवति इदानीम् अहं प्रेजेंट करोमि किञ्चित् दर्शयामि भवतः तेन मे समीचीनं भविष्यति अत्र दृश्यते भवन्तः दृष्टन्ति वा न दृश्यते अत्र अस्ति अत्र कथं छन्दसः ज्ञानं भवति कथम् अत्र उच्चारणं कीदृशं करणीयम् एतद् वक्तुम् अहम् एकवारं किञ्चित् बोधयामि अनन्तरं भवन्तः अपि उच्चारणं करिष्यन्ति यथा उपजाति छन्द सामान्यरूपेण तु अनुष्टुप् छन्दः अस्ति अनुष्टुप् छन्दसि तु भवन्तः बहूनां श्लोकानां तत्र पश्यन्ति न यथा साहित्य संगीत कला विहीनः साक्षात् पशुपुच्छ विषाणहीनः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनां नाम साहित्य संगीत कला एतेषु ये विहीनाः भवन्ति ते यथा पशवः भवन्ति तादृशाः तेषामपि गणना भवति तेषामपि सिंहपुच्छ इत्यादिकं भवति खलु न तथैव केवलं नास्ति पुच्छविषाणहीनाः ते भवन्ति पुच्छ नास्ति पुच्छ नास्ति तथा विषाण सिंह नास्ति न अनन्तरं तेषां गणना पशु एव नाम ते पशवः एव इति भवति तु अत्र अनुष्टुप् छन्दः अस्ति अत्र वयं तथैव अनुष्टुप् छन्दसः उदाहरणम् अग्रे द्वयम् अस्ति अहम् आगच्छामि पूर्वं लघु लघु ये तत्र सन्ति तेषां यथा अत्र अस्ति स्वायत्तमेकान्तहितं विधाता विनिर्मितं छादनमज्यतायाः विशेषतः सर्वविधं समाजे
विभूषणं मौनपण्डितानाम्। अत्र यदि छन्दसः नाम स्वीकुर्मः चेत् अत्र उपजातिः छन्दः अस्ति। उपजातिः इत्युक्ते यत्र स्यादिन्द्रवज्र यदितौ गगौ जगौगः, अनन्तरम् उपेन्द्रवज्र प्रथमे लघौ सा, द्वयोः अत्र मिश्रणम् अस्ति। अतः उपजाति छन्दः इति उपजाति छन्दसः निष्पत्तिः भवति। तु अत्र पश्यामः चेत् सूक्तिः अस्ति विभूषणं मौनं पण्डितानाम् अपण्डितानां मूर्खाणां विभूषणम् आभूषणं किं भवति? मौनं भवति। तु अनेन ज्ञानं भवति, सूक्तीनामपि ज्ञानम् अभवत्। इतोपि किं कथम् उच्चारणं करणीयं, यथा अत्र तु ज्ञातवन्तः कुत्र अनुस्वारः भवति, तस्य अनुस्वारस्य कथम् उच्चारणं करणीयं। विनिर्मितं छादनमज्यताया, तकारात् अनुस्वारः अस्ति, ततः परं छकारः अस्ति, छकारस्य पञ्चमाक्षरं ञ, तर्हि अत्र ञ इति योजयितुं शक्नुमः। विनिर्मितं छादनमज्यतायाः विशेषतः सर्वविधां समाजे, अत्रापि किं कृतवान्? विसर्गस्य स्थाने सकारं योजितवान् सन्धिं कृत्वा। तर्हि अनेन सन्धिज्ञानम् अपि अभवत्। सन्धिः कथं करणीयं न सन्धिज्ञानम् अत्र अभवत्। अनन्तरं विभूषणं मौनमपण्डितानां, ळकारस्य उपरि अनुस्वारः अस्ति, किन्तु ततः परं किं? मकारः। अतः पञ्चमाक्षर पवर्गस्य पञ्चमाक्षररूपेण मकारः। विभूषणम्, अत्र मकारस्य उच्चारणं कुर्मः, अनुस्वारस्य नाम न इति न भविष्यति, मकारस्य उच्चारणं भविष्यति। विभूषणं मौनमपण्डितानां, बहवः किं कुर्वन्ति? मौनम् अपण्डितानाम् एवम् उच्चारणं कुर्वन्ति। किं तत् समीचीनं? न। तत्र श्लोके वर्णितं भवति यथा लिखितं, जहाँ स्टाप वहीं से आप स्टाप, यत्र यत् लिखितं तदेव तथैव उच्चारणं करणीयम्। इतोपि अस्मिन् शिखरिणी अत्र छन्दसि अस्ति। रसैरुद्रैश्चिन्ना यमनसफलागाशेखरिणी, अत्र शिखरिणी छन्दसः लक्षणं नाम रसैः षट् संख्यायां विरामः, अनन्तरं रुद्र एकादश, अनन्तरं षट्, कति वर्णाः? 17 वर्णाः अभवन्। एकस्मिन् चरणे 17 वर्णाः भवन्ति। षट् मध्ये पहले 6 पे स्टॉप करिए, दूसरा स्टॉप 11 पर। तो यदा किञ्चिज्योऽहं विरामं कृतवन्तः, अनन्तरम् अग्रे द्वीप एव मदान्दासमभवम् तदा सर्वज्योऽस्मि यभवदवलितं मम मनः। यदा किञ्चित् बुधजनसकाशादवगतं तदा मुमुक्षोऽस्मीति ज्वर एव मतो मे व्यापगतः। यदा किञ्चित् ज्योः, अहम् उच्चारणं कृतवान् ज्योहं न। बहवः किं कुर्वन्ति, यत्र उच्चारणं यदस्ति अवग्रह चिह्नम्, अत्र यस् यत् लिखितमस्ति अवग्रह इति उच्यते। बहवः किं कथं वदन्ति, कथं पठन्ति? यदा किञ्चिज्यो अहं, छन्दभङ्गः अभवत्। इतोपि भवन्तः यत् नास्ति तर्हि किमर्थं योजयन्ति? तत्र यदि तस्य विभागं कुर्वन्ति तदा वक्तुं शक्नुवन्ति न। तर्हि एवम् एकस्य छन्दसः इतोपि वदामि, अनन्तरं भवन्तः किञ्चित् अभ्यासं करिष्यन्ति। यथा शार्दूलविक्रीडित छन्दसि अस्ति सरस्वती वन्दनं भवन्तः पठन्ति खलु? तर्हि सरस्वती वन्दना या कुन्देन्दुतुषारहारधवला, छन्दसि किं भवति? भवतां गतिः तीव्रा भवितुं शक्नोति, आपकी गति जल्दी हो सकती है, किंतु यथा उच्चारणं करणीयं, यथा तत्र छन्दसः नियमः तथैव उच्चारणं करणीयम्।
यथात्र पश्यामः कश्चिदेकः शीघ्रं पठति। शक्यो वारयितुं जलेन हुतभो क्षत्रेण सूर्यातपो नागेन्द्रो निशिताङ्कुशेन समदो दण्डेन गोगर्दभौ व्याधिर्भेषज संग्रहैश्च विविधैर्मन्त्रप्रयोगैर्विषम् सर्वस्यौषधमस्ति शास्त्रविहितम् मूर्खस्य नास्त्यौषधम्। नाम मूर्खाणाम् औषधं नास्ति। अत्र सूक्तिः अपि अस्माभिः प्राप्ता। तर्हि अत्र वयं दृष्टवन्तः कथम् उच्चारणं करणीयं छन्दसा। कश्चिदेकः शनैः शनैः पठति, तदापि समस्या नास्ति। कथं? शक्यो वारयितुं जलेन हुतभू क्षत्रेण सूर्यातपो नागेन्द्रो निशिताङ्कुशेन समदो दण्डेन गोगर्दभौ व्याधिर्भेषजसंग्रहैश्च विविधैर्मन्त्रप्रयोगैर्विषम् सर्वस्यौषधमस्ति शास्त्रविहितम् कस्य नास्त्यौषधम्। अत्र वयं दृष्टवन्तः किम् कथं व्याधिर्भेषजसंग्रहैश्च विविधैः इति उक्तवान्। नाम यत्र रकारः अस्ति अन्ते अस्ति, यतोहि आरंभे आधार रा करके तुम का उच्चारण नहीं कर सकते हैं। अतएव अत्र तादृशम् उच्चारणं करणीयं। न छन्दभङ्गः न स्यात्, तथा च लय यथा अस्ति तथैव भवेत्। एकमपि शब्दं योजयामः, एकमपि वर्णं मात्रां तत्र त्यजामः चेत् लयभङ्गः भविष्यति, लयभङ्गः भविष्यति, दोषाः भविष्यन्ति। अतः एवम् अहं बोधितवान्। कश्चित् यदि कश्चित् पठितुम् इच्छति अत्र अथवा किमपि श्रावयितुम् इच्छति तर्हि अहं किञ्चित् बोधयामि, यदि असम्यक् भवति तदा अथवा दर्शयामि। भवन्तः सर्वप्रथमं यथात्र अस्ति ननमययुतेजं मालिनी भोगिलोकैः। न अत्र मालिनी छन्दः अस्ति। तर्हि अस्य उच्चारणं कथं करणीयम्? अधिगत परमार्थान् पण्डितान् मावमस्थास्त्रीणमिव लघुलक्ष्मीर्नैव तान् संरुडधे अभिनवमदलेखा श्यामगण्डस्थलानां न भवति विसतन्तुर्वारणं वारणानाम्। अब यथा भवन्तः छन्दानुगुणं पठन्ति सर्वे मन्त्रमुग्धाः भवन्ति। सावधानतया शृण्वन्ति, न सावधानाः भवन्ति। ओ कश्चित् वदति या कुन्देन्दुतुषार हार धवला अथवा अन्यत् एवं किम् अधिगत परमार्थान् पंडितान् माव मंथा आस्तानमिव। तु अत्र दोषयुक्तं वदन्ति तदा समस्या भवति। कश्चित् यदि अस्य मालिनी छन्दसः श्लोकस्य उच्चारणं कर्तुम् इच्छति चेत् हस्तम् उत्थापयेत्। वयं किञ्चित् अभ्यासमपि कुर्मः। कश्चिदस्ति? यदि कश्चित् हस्तम् उत्थापयति महेन्द्र महोदय तदा वदतु। प्रिया श्रीवास्तव महोदय हस्तम् उत्थापितवती। अधिगत परमार्थान् पंडितान् मावमस्थास्। अब अन्ते किमस्ति? विसर्गः संस्थाः न मावमस्थाः, अतः सकारः अस्ति, अतः पूर्वमेव वक्तव्यम्, अन्यथा स्त्रीणमिव न वक्तुं शक्नुमः न। अतः मस्थाः इति वदामः। मस्थास् वदतु। पंडितान् मावमस्थास्। अग्रे लघु। हाँ
किमस्ति, प्रथमे यदा आरोहयुक्तं वदन्ति अनन्तरं किञ्चित् अवरोहः स्यात्, ऊपर नीचे करके बोलेंगे तदा किञ्चित् समीचीनं तया भवति न। अधिगत परमार्थान् पंडितान् मावमस्थास् त्रीणमिव लघुलक्ष्मीर्नैव तान् संरुडद्धि। अत्र यद् भवन्तः श्लोकोच्चारणे किमस्ति, भवन्तः यदि तत्र काठिन्यम् अनुभवन्ति, अत्र किमस्ति, केवलं वदति यत्र यतिः तत्र विरामः कथं करणीयः। अन्यथा तु यथा भवन्तः इच्छन्ति, मान लीजिए कि आप कक्षा 2-5 के विद्यार्थी हैं ना, तो तत्रैव पठन्तु अधिगत तत्र द्वित्राणां वर्णानां पहले 2 वर्ण या फिर 3 वर्ण अथवा 4 वर्ण एवं भवन्तः स्वीकृत्य उच्चारणं कर्तुं शक्नुवन्ति न। तर्हि अधिगत परमार्थान् पंडितान् मावमस्थास्। धीरे धीरे पढ़ेंगे और देखते चलेंगे आगे का वर्ण क्या है। अलका महोदय हस्तम उत्थापयति, एक बार पठत भवति। मावमस्थास्। हम्म हम्म अभिनव मदलेखा। हम्म अन्ते अस्ति न, अतः किञ्चित् अभिनव मदलेखा श्यामगण्डस्थलानाम्। अन्तिमं चरणमस्ति यथा तादृशं पठनीयं यत् अन्तः भवति। न भवति विशतन्तुर्वारणं वारणानां। पठतु अन्तिमं चरणम्। उत्तमं, शोभनम्। अग्रिमे वयम् अन्यत् चरणं अन्यं श्लोकं पश्यामः। अत्र वसन्ततिलका अस्ति। वसन्ततिलका उक्ता वसन्ततिलका तवजाजगौगः अम्भोजिनी वनविहारविलासमेव हंसस्य हन्ति नितरां कुपितो विधाता न त्वस्य दुग्धजलभेदविधौ प्रसिद्धाम् वैदग्ध्यकीर्तिमपहर्तुमसौ समर्थः न। वसन्ततिलका छन्दः अस्ति। अत्र वसन्ततिलका छन्दसः पठनं कर्तुम् अमित शुक्ल महोदयः हस्तम् उत्थापितवान्। अस्तु सर्वेभ्यः। अत्र एक निमेष महोदय, अत्र उक्ता वसन्ततिलका तभजा जगौगः कुत्र विरामः वदति। अम्भोजिनी वनविहारविलासमेव। अन्तिमेषु तत्र पञ्चवर्णे वर्णात् पूर्वं किञ्चित्, किन्तु श्वासः न स्वीकरणीयः। अत्र तथा किमपि उक्तमेव नास्ति। चरणस्य अन्ते एव यतिः अस्ति, अतः तावत् एकस्मिन्नेव पद्ये वक्तव्यम्। वदतु। सम्यक्, शोभनम्, उत्तमः प्रयासः भवत्याः। किमस्ति, अनेन किं ज्ञानं भवति। छन्दसः ज्ञानं ज्ञानम् अभवत्, अलङ्कारस्य ज्ञानं भविष्यति, इतोपि सन्धेः ज्ञानं भविष्यति, सन्धि कुत्र, उच्चारणस्य ज्ञानं भविष्यति, कथं करणीयं। यदा एतस्मिन् क्रियां पश्यन्ति श्लोके, तदा भवन्तः स्वयमेव अनयनं कृत्वा अस्य अर्थमपि कर्तुं शक्नोति। अग्रिमे अस्ति साधुलिपिछन्दः अस्ति प्रसिद्धः यथा
भवति याकुन्देन्द्रदोषाकारः तथैव तत्रापि अस्ति केयूराणि न भूषयन्ति पुरं हारानचन्द्रोज्ज्वला न सूर्यास्वैर्यदिमा सजौ सततगाः जादुरविक्रीडितम्। तर्हि कल्पना भवती पठितुम् इच्छति अथवा अन्ये अपि भवन्तः हस्तम् उत्थापयन्तु उत्साहेन। किमस्ति यदा भवन्तः पठिष्यन्ति तदैव अभ्यासः विकासः च भवति। कल्पना महोदय। किम्? आम् महोदय अत्र अनुष्टुप् छन्दः नास्ति, अतः अनुष्टुप् छन्दवत् न भविष्यति न। सूर्य इत्युक्ते तत्र सप्त न अरे क्षमतां द्वादश सूर्याः आदित्याः भवन्ति न। अनन्तरम् अश्व इत्युक्ते सप्त, तो 12 और 7 पर यति होगी। 12 वर्णों तक आपको लगातार बोलते चले जाना है। कथम? केयूराणि न भूषयन्ति सत्पुरुषम्। अत्र 12 वर्णाः अभवन्। पश्यन्तु, केयूराणि 4 5 6 7 8 9 10 11 12 अनन्तरं 7 हारा न 1 2 3 4 5 6 7 ये अर्ध वर्णाः भवन्ति, तेषां गणना न भवति। तर्हि 12 और 7 पर यति होगी न। इदानीं पठतु भवती पुनः। अनेन पठन्ति तदा उच्चारणे अपि दोषः अस्ति वा नास्ति न इत्यपि ज्ञानं भवति। इतोपि भवत्या प्रयासः करणीयः न। दोषाः सन्ति, आरम्भे भवन्ति एव न। तर्हि अर्चना दुबे महोदय, भवती अस्यैव श्लोकस्य अथवा अग्रिमश्लोकस्य वाचनं, यतोहि अस्मिन्नेव छन्दसि अस्ति, तर्हि अस्य श्लोकस्य वाचनं कर्तुम् इच्छति चेत् वदतु। हाँ, विद्यानाम्। किंचित भवती न कॉमा इति दृष्ट्वा दोषं कृतवती। द्वितीयं सर्वेषां चरणानां भवत्या भावः तथैव आसीत्। विद्यानां नरस्य रूपवचनं विद्याभोगे तत्र किञ्चित् परिवर्तनं करणीयम्। आरोहः स्यात् न। अन्यः कश्चित् कल्पना महोदय भवती पठितुम् इच्छति? हाँ, अग्रिमम्। महोदय, मध्य विरामः न स्वीकरणीयः। केवल 2 ही स्थानों पर आपको विराम लेना है। क्षान्तिश्चेत् कवचेन किं किमरिभिः क्रोधोऽस्ति चेत् देहिनां ज्ञातिश्चेदनलेन किं यदि सृहेत् दिव्यौषधये किं फलम् किं सर्पैर्यदि दुर्जना किमुदनैर्विद्या नवद्या यदि व्रीडा चेत् किमु भूषणैः सुकविता यद्यस्ति राज्येन किम् यद्यस्तिराज्येन किम्। एवं न तत्र किञ्चित् आरोहः अवरोहः अपि स्यात्। यत्र उच्चारणं करणीयं, यत्र
तत्र यतिः अस्ति तत्रैव यतिः स्वीकरणीयः, मध्ये कुत्रापि यतिः न स्वीकरणीयः। हाँ, गीतावशिष्ठ महोदय, भवती अनन्तरं प्रयासं करोतु, अनेन सम्यक् भविष्यति। गीता गीतावशिष्ठ महोदय, अन्यः किमपि न उक्तवान्? क्षमा किल, हाँ, अच्छा अस्तु, वदतु गीता महोदय। ये चैवं पुरुषास् कलास्तु कुशलास् न कुशलास् तेष्वेव लोकस्थितिः। समीचीनम्, उत्तमः प्रयासः भवत्या, बहु समीचीनं न। अनन्तरं क्षमा, क्षमा महोदया पठिष्यति, अग्रिमं दर्शयामि। अत्र वसन्ततिलका छन्दसि अस्ति न, जाड्यं धियो हरति सिञ्चति वाचि सत्यं। वदतु महोदय। सिञ्चति, अत्र लक्षणम् एवम् अस्ति, शृणोतु शृणोतु महोदय पूर्वम्। उक्ता वसन्ततिलका तभजा जगौगः, जाड्यं धियो हरति सिञ्चति वाचि सत्यं, मानोन्नतिं दिशति पापमपाकरोति, चेत प्रसादयति दीक्षु तनोति कीर्तिं, सत्संगति कथय किन्न करोति पुंसाम्। अत्र पश्यामः चेत् अत्र वयं दृष्टवन्तः किं, चेत प्रसादयति। पूर्वं तु यत्र कुत्रापि द्वित्ववर्णाः भवन्ति तेषां तथा उच्चारणम् अत्र उपध्मानीयः अस्ति न, पफाभ्यां प्रागर्थपूर्वविसर्गो न उपध्मानीयः, अत्र जिह्वामूलीयः। तर्हि विसर्गस्य अर्धविसर्गवत् उच्चारणं भवति, चेत। तर्हि कथं, विसर्गस्य स्थाने पकारं योजयन्तु, विसर्गस्य स्थाने अत्र ककारः अस्ति यतः ककारं योजयन्तु। चेत प्रसादयति दीक्षु तनोति कीर्तिं, सत्संगति कथय किन्। अब किम् अस्ति, अनन्तरं नकारः अस्ति, यतः अत्र नकारवत् भविष्यति। सत्संगति कथय किन्न करोति पुंसाम् न, अनेन भवन्तः एवमेव अन्ते एकः कश्चित् कुर्यात्, यतोहि समयः अपि अधिकः अभवत्। मन्ये समयस्तु तत्र दत्तः आसीत् 12 यावदेव। कश्चिदेकः अन्य भिन्नछन्दसः अहं दर्शयामि। द्रुतविलम्बित, सम्यक्, हाँ, द्रुतविलम्बित न भवत् न। द्रुतविलम्बितमाह नभौ भरौ, द्रुतविलम्बितमाह नभौ भरौ, द्रुतविलम्बितमाह नभौ भरौ। पूर्वं शीघ्रम्, अनन्तरं किञ्चित् गतिः अनन्तरं विलम्बितं। अनेन कारणेन अस्य नामस्ति द्रुतविलम्बितं। एकः पश्यति, यः न पठितवान् कश्चित् एकः अन्तिमः पठेत्, हस्तस्य उत्थापयेत्, उच्चारणं कृत्वा दर्शयामि। अकरुणत्वमकारणविग्रह परधने परयोषिति च स्पृहः, सुजनबन्धुजनेष्वसहिष्णुता
भवेत् सेधमेदं हेतोरात्मनाम्। अत्र अस्मिन् छन्दसि बहवः स्तोत्राः तत्र पठिताः सन्ति। कल्पना खोपे महोदय पठितुमिच्छति। कल्पना महोदय प्रारम्भं करोतु। ध्वनिः गच्छति मम? अस्तु, तर्हि कश्चित् पठितुम् इच्छति चेत् समीचीनम्, अन्यथा उच्चारणं करणीयम् इति बोधितवान्। एवमेव सुभाषितानां हर्षदा महोदय पठितुम् इच्छति। चलतु। नाम भवन्तः न पठिष्यन्ति चेत् अभ्यासः कथम्? अभ्यासः आवश्यकः न? चलतु, अन्तिमं पठिष्यति, अन्तिमरूपेण हर्षतु। बहु शोभनम्, उत्तमम्। तर्हि इदानीं भवतां सर्वेषां समयः मन्ये अहं 10 निमेषात् अधिकमेव बोधयितुं स्वीकृतवान्। अतः एवमेव विभिन्नेषु तत्र छन्दसु श्लोकाः सन्ति। भवन्तः अनेन पठितुं शक्नुवन्ति। अहं PDF प्रेषितवानस्मि। तस्य महेन्द्रमहोदय भवद्भ्यः प्रेषयिष्यति। तर्हि तावदेव। भवन्तः मम कृते समयं कल्पितवन्तः, अतः भवद्भ्यः सर्वेभ्यः अपि अहं धन्यवादं वितनोमि। तथैव च ये अत्र, यतोहि अत्र ज्येष्ठाः बहवः सन्ति मत्तः न, तर्हि छात्राः इति तु वक्तुं समीचीनं न भवति। प्रशिक्षकाः ये सन्ति तेभ्यः सर्वेभ्यः बहूनां, अत्र मम दादीजी पितामही अपि अस्ति, मीना महोदयां दादी इति वदामि। नाम मम यथा मम परिवारः अस्ति तथैव अहं संस्कृतपरिवारः इति अपि चिन्तयामि। तथैव महेन्द्रमहोदय मम कनिष्ठः अनुजः अस्ति। अन्येपि एवमेव सुहृद्भावः भवति सर्वैः। तो भवद्भ्यः सर्वेभ्यः अपि धन्यवादं व्याहरामि। भवन्तः सर्वेपि मम कृते समयं कल्पितवन्तः। ये केपि यत्किमपि यदि कापि त्रुटिः अभवत् तर्हि तद् मम अस्ति, अतः क्षम्यताम्। यदि किमपि विशिष्टं प्राप्तवन्तः, ज्ञातवन्तः, तर्हि तद् भवतां विदुषां तत्र गुरूणाम् अस्ति इति उक्त्वा एव अहं विरमामि। तावत् शुभमङ्गलं। नमो नमः। सादरं धन्यवादः। नस्य आशयः शकटं। शकटं भवति बैलगाड़ी। तो बैलगाड़ीतः पञ्चहस्ताभ्याः दूरी स्थापनीया भवति। तथैव 10 हस्तेन वाणिज्यम्। अश्वः भवति, अश्वतः 10 हस्तात्मकः दूरी स्थापनीया। गज हस्रसहस्रेण, यदा गजः भवति तेन सह दूरी स्थापनीया। सहस्रेण हस्तानां 100 हाथ इति। देशत्यागेन दुर्जनं। परञ्च यत्र दुर्जनाः भवन्ति, खलजनाः भवन्ति, तत्र कदापि न गन्तव्यं। तद् स्थानं सर्वदा त्यक्तव्यं भवति। अस्तु, कार्यक्रमस्य अन्तिमवेला अस्ति। अस्माकं मध्ये उपस्थितः अस्ति अस्माकं प्रशिक्षकः श्रीमन्तः सत्यं महोदयः। अहम् अग्रजाय विनिवेदयामि, कृपया अद्यतन कार्यक्रमे ये समागताः आसन् तेषां धन्यवाद ज्ञापनं कृत्वा कार्यक्रमस्य समापनं कुर्वन्तु। श्रीमन्तः सत्यं मिश्र महोदयः। हरि ओम्। सर्वेभ्यः नमो नमः।
सर्वप्रथमं समापन सत्रे समागतेभ्यः संस्कृत सेवकेभ्यः सर्वेभ्यः धन्यवादाः। सत्र संचालकेभ्यः सर्वप्रथमं धन्यवादं ज्ञापयामि, यतोहि धन्यवादाय सत्र संचालकेन आदिष्टोऽहम्। उत्तर प्रदेश संस्कृत संस्थानतः विभिन्नाः योजनाः प्रचलन्ति। तासु योजनासु एका योजना अस्ति ऑनलाइन पाठ्यक्रम निर्माण योजना, येन माध्यमेन वयं सर्वेपि अत्र अस्मिन् समापन सत्रे समागताः स्मः। अस्माकं सौभाग्यं कश्चन सर्वकारः संस्कृताय अनेन प्रकारेण प्रचाराय प्रसाराय कार्यं कुर्वन् अस्ति। सर्वप्रथमम् अस्माकं संस्थानस्य निदेशकवर्येभ्यः विनय श्रीवास्तव महोदयेभ्यः धन्यवादः। तदनन्तरं योजना प्रमुखेभ्यः भगवान सिंह महोदयेभ्यः धन्यवादः। प्रशिक्षण प्रमुखेभ्यः श्रीमद्भ्यः सुदेश कुमार मिश्रेभ्यः धन्यवादः। अस्मिन्नेव क्रमे निरन्तरं संलग्नाः अस्माकं संयोजकाः, तेभ्यः सर्वेभ्यः धन्यवादः। व्यस्तेषु समयेषु अस्माकं मध्ये समुपस्थिताः सन्ति अस्माकं ज्येष्ठाः प्रशिक्षकाः श्रीमन्तः गोपालकृष्ण महोदयाः। एतेभ्यः महोदयेभ्यः संस्थानपक्षतः धन्यवादं ज्ञापयामि, यतोहि महोदयेन अस्माकं सम्यक्तया स्वल्पे काले बोधितवन्तः। महोदयैः बोधितैः अस्माभिः। सुभाषितम् इत्युक्ते किं? सुष्ठुतया भाषणं यद् भवति तदेव सुभाषितं। सम्यक्तया किमस्ति, यथा वयं वदामः तदनुगुणं व्यवहारम् अस्माकं मध्ये भवति। अथवा भवान् यदि सम्यक्तया वदति, अशब्दान् न प्रयुङ्क्ते, तर्हि कश्चनपि तत्र अहितकरः अपि हितकरः भविष्यति। यदि सम्यक्तया भाषणं नास्ति, प्रेमः तु अस्ति, भावः तथा शब्देन न दृश्यते, तदा वातावरणम् असम्यक् निर्मितं भवति। अयन्निजः परोवेति गणनालचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। तो एते महोदयाः तादृशाः एव सन्ति, उदारचरिताः सन्ति। तो व्यस्तेषु समयेषु आगतवन्तः, अस्मान् बोधितवन्तः। तदर्थं महोदयेभ्यः धन्यवादः। सत्र संचालकेभ्यः महेन्द्र मिश्र महोदयेभ्यः धन्यवादः। आगतेभ्यः अतिथेभ्यः स्वागतकृतेभ्यः आचार्य योगेश महोदयेभ्यः अपि धन्यवादः। सविता महोदयायै अपि धन्यवादः। तदनन्तरम् अस्याः योजनायाः ये प्राणभूताः सन्ति तेभ्यः अपि धन्यवादः। अधुना अधिकं नोक्त्वा विरमामि। सर्वेभ्यः नमो नमः, धन्यवादः। जयतु संस्कृतं, जयतु भारतम्। सर्वेषां धन्यवादं कृतवते अस्माकम् अग्रजः सत्यं महोदयाय अपि धन्यवादं वितरणोम्यहम्। अग्रे अस्ति शान्तिमन्त्रं। शान्तिमन्त्राय अहं शशाङ्क शुभाङ्ग महोदयम् आह्वयामि। कृपया आगत्य शान्तिमन्त्रं वदतु। शशाङ्क शुभाङ्ग महोदय। नगरे नगरे ग्रामे ग्रामे विलसतु संस्कृत वाणी, सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जलागति सारा, छल छल कल कल प्रवहतु दिश दिशि पावन संस्कृत धारा। ओम सर्वे भवन्तु सुखिनः
सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। नमो नमः महोदय, सर्वेभ्यो नमो नमः।